देहे पातिनी का रक्षा यशो रक्ष्यम पातवत् नरः पातितकायोऽपि यशः कायेन जीवति। सहृदयाः दर्शकाः, वार्तावली कार्यक्रमे भवतां सानन्दम् अस्तु स्वागतम्। मुकुलः अहं प्रणमामि भवतः सर्वान् दर्शकगणान्। सततं कर्मलीनाः प्रियाः प्रेक्षकाः नानाविध घटनाक्रमान् समादाय अत्र उपस्थिता अहं सत्यप्रिया अपि भवद्भ्यः नमनाञ्जलिं समर्पयामि। सत्यप्रिये, अस्मदीया भारतीया चिन्तनधारा अस्ति यत् जनाः सत्कर्म मार्गस्य अनुसरणद्वारा सद्गतिं प्राप्नुवन्ति। वेदेभ्यः आरभ्य उपनिषत्सु पुराणादिषु किं वा सर्वत्र एव सत्कर्मणां माहात्म्यं दृग्गोचरी भवति। सर्वथा सिद्धं हि एतत्, यतः अस्मिन् सञ्चरणशीले संसारे सत्कर्मणाम् अभ्यासेन एव प्राप्तज्ञानाः सांसारिकबन्धनादिभ्यः विमुच्य सुखदुःखेषु सर्वदा एव समभावत्वं धारयन्ति, परमानन्दं च प्राप्नुवन्ति। दर्शकाः, अद्यतनं सुभाषितम् अपि एतम् एव ज्ञानदं विचारं सबलं करोति। दिवसेनैव तत् कुर्यात् येन रात्रौ सुखं वसेत्, यावत् जीवं च तत् कुर्यात् येन प्रेत्य सुखं वसेत्। दिन भर ऐसा काम करना चाहिए जिससे रात में चैन की नींद आ सके। वैसे ही जीवन भर ऐसा काम करना चाहिए जिससे मृत्यु पश्चात सुख मिले, अर्थात सद्गति प्राप्त हो। One should perform such actions throughout the day that one may sleep peacefully in the night. Similarly, one must perform such acts throughout life that one may pass off from this world peacefully and contented. मुकुल, संसारे यथा कथञ्चित् सर्वे एव कर्मबन्धनेषु लग्नाः सन्ति। एतद्धि कारणं यत् सम्पूर्णेऽपि संसारे नानाविधाः घटनाक्रमाः अहर्निशं प्रवर्तमानाः सन्ति। सत्यम्, आयान्तु दर्शकाः, तान् एव कर्मबन्धनपरकान् घटनाक्रमान् विलोकयितुं चलामः अग्रिमं प्रवाहि वार्ता प्रभागं प्रति। प्रधानमन्त्री नरेन्द्र मोदी वाराणस्यां काशी तमिल संगम इत्याख्यस्य कार्यक्रमस्य उद्घाटनं कृतवान्। एतस्य कार्यक्रमस्य उद्देश्यं काशी तमिलनाडोः युगपुरातनस्य सम्बन्धस्य उत्सवाचरणमात्रम् अस्ति। एकमासावधिकस्य काशी तमिल संगम कार्यक्रमस्य माध्यमेन उत्तरदक्षिणभारतयोः जनानां मध्ये सम्बन्धः इतोपि सुदृढः सम्भवेत्। अरुणाचल प्रदेशस्य ईटानगरे प्रथमस्य ग्रीनफील्ड डोनी पोलो इत्याख्यस्य विमानपत्तनस्य उद्घाटनं प्रधानमन्त्री नरेन्द्र मोदी कृतवान्। एतत् विमानपत्तनं प्रायः 40,600 कोटिरूप्यकाणां व्ययेन निर्मितमस्ति। एतेन सह एव प्रधानमन्त्रिणा 600 मेगावाट् शक्तियुतं कामिङ्ग जलविद्युत् केन्द्रं राष्ट्राय समर्पितम्। इंडोनेशिया देशस्य राष्ट्रपतिः विडोडोः भारताय G20 इत्यस्य अध्यक्षपदं समर्पितवान्। एतस्मिन् अवसरे प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् सर्वे लोकतन्त्रस्य जननी इत्येवं प्रथिते भारते एतद् द्वितीय महोत्सवे भागं गृह्णेयुः इति वयम् इच्छामः। स कथितवान् यत् भारतस्य G20 इत्येतदीयाध्यक्षं समावेशि महत्वाकांक्षी निर्णायकं कार्यप्रधानं च भविष्यति। लोकसभाध्यक्ष ओम बिरलाः मुख्यातिथिरूपेण दिल्लीनगरे पञ्चम प्राकृतिकचिकित्सादिवसस्य उत्सवे भागं गृहीतवान्, यस्मिन् देशस्य शतशः वैद्याः, योगाचार्याः, आयुर्वेदाचार्याः च भागं गृहीतवन्तः। अस्मिन् अवसरे प्राकृतिकचिकित्सायाः परामर्शपरस्य च शिबिरस्य आयोजनमपि अभवत्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः भोपालनगरस्य जनजातीय संग्रहालयस्य दर्शनं कृत्वा तस्य अवधारणा वस्तु प्रदर्शन पद्धत्योः प्रशंसां कृतवती। अस्मिन् संग्रहालये विभिन्नानां जनजातीय समुदायानां जीवनशैली प्रदर्शिता अस्ति। अस्मिन् अवसरे मध्यप्रदेशस्य राज्यपालः मंगूभाई पटेलः, मुख्यमन्त्री च उपस्थितौ आस्ताम्। देशे नैजान्तरिक्ष समवायद्वारा निर्मिता विक्रम एस इत्याख्या प्रक्षेपणी सफलतया प्रक्षेपितं गता। हैदराबादस्य स्काईरूट एरोस्पेस इत्यस्य नैजान्तरिक्ष समवायस्य विक्रम एस इत्याख्यायाः प्रक्षेपण्याः श्रीहरिकोटा नगरस्य सतीश धवनान्तरिक्ष केन्द्रात् उड्डयनम् अभवत्। भारतेन 20 वर्षे अन्तरिक्षक्षेत्रस्य प्रचारार्थं निजक्षेत्रम् उद्घाटितम्।
जगत्प्रसिद्धस्य बद्रीनाथधाम्नः द्वाराणि शीतकालं यावत् पिहितानि। बद्रीनाथधामद्वारपिधानेन सह एव गङ्गोत्री, यमुनोत्री, केदारनाथ इत्येतत् तीर्थयात्राक्रमः अपि सुसम्पन्नः। एकतः तु भारतीया चिन्तनधारा सत्कर्मणां महत्त्वं शिक्षयति, अपरतः एषा अस्माकं गौरवमयस्य इतिहासस्य अपि महत्त्वं ख्यापयति। सत्यम्, अस्माकं देशस्य गौरवमये इतिहासे यावत् माहात्म्यम् अन्यसंस्थानानाम् अस्ति तावत् एव माहात्म्यं शिक्षणसंस्थानाम् अपि। एतेषु शिक्षणसंस्थानेषु संस्कृतं किं वा भारतीयज्ञानपरम्पराम् आधृत्य अनेकानि शोधकार्याणि प्रचलन्ति एव। एतस्मिन्नेव वर्गे राराज्यते पुणेस्थः ऐतिहासिकः डेक्कन् महाविद्यालयः, यत्र हि लोकमान्य बालगङ्गाधरतिलकवर्यः अपि अध्ययनं कृतवान्। अत्र संस्कृतशब्दकोशम् आधृत्य एकं विशिष्टं परियोजनाकार्यं प्रचलति। दर्शकाः, तर्हि जानीमः अस्य परियोजनाकार्यस्य विषये एतेन विशेषप्रतिवेदनेन। नमो नमः। अहमस्मि मयूरी। अपि जानन्ति भवन्तः विश्वस्य महत्तमः कोशः कः इति? इदमेव ज्ञातुम् अद्य अहम् उपस्थितास्मि डेक्कन् कालेज् मानितविश्वविद्यालये। एतत् विद्यापीठं भारतस्य प्राचीनप्रमुखसंस्थासु तृतीयम्। विद्यापीठस्य अस्य स्थापना 1918-तमे वर्षे जाता। अस्य विद्यापीठस्य स्थापना संस्कृतपाठशालारूपेण अभवत्। ततः परम् एतत् डेक्कन् कालेज् इति नाम्ना ख्यातिं गतम्। संस्कृतेन सहैव अन्येषां विषयाणामपि पाठनम् अत्र आरब्धम्। बालगङ्गाधरतिलकः गुरुदेवराङ्गणे, द्वारकानाथकोटणे सह आर्जी भाण्डारकरः, प्राध्यापकः किलहौरमहोदयः इत्यादयः विश्वख्यातिं गताः महाभागाः अस्य विद्यापीठस्य एव छात्राः आसन्। 1948-तमे वर्षे अस्य विद्यापीठस्य निर्देशकः, संस्कृतपण्डितः एवं विश्वविख्यातः भाषाशास्त्रज्ञाः प्राध्यापकाः सुमित्रमङ्गेशकर्त्रीमहोदयाः आसन्। इत्येतैः अस्य ऐतिहासिकतत्त्वाधारितस्य संस्कृतकोशस्य सङ्कल्पना कृता। एतत् पूर्वं कोशान्तरसत्त्वभिः संस्कृतस्य एतादृशः कोशः नासीत्। जगति अल्पीयासानामेव भाषाणाम् ऐतिहासिकतत्त्वाधारितकोशः वर्तते। तत्रापि संस्कृतस्य अयं कोशः अद्वितीयः एव। विश्वस्मिन् ऑक्सफोर्ड आङ्ग्लकोशः सर्वत्र विख्यातः। अयं कोशः शताधिकवर्षेभ्यः प्रसिद्धिं गतः। एवम् अत्यन्त बृहत् अपि, किन्तु अस्य अपेक्षया अपि अयं संस्कृतस्य कोशः आकारेण त्रिगुणितः। अस्य मुख्यकारणं तु संस्कृतस्य प्रायः 5,000,000-वर्षीया परम्परा। अस्यां परम्परायां विद्यमानग्रन्थेषु 63 विषयेषु प्रायः 1,500 ग्रन्थाः कोशनिर्माणाय चिताः। अन्ये कोशाः नाम ब्योथलिङ्ग् रोथ् इत्येताभ्यां प्रकाशितः एकः संस्कृत-जर्मन-भाषाकोशः अस्ति। तदनु सर् मोनियर् विलियम्स् महोदयेन निष्पादितः अपरः संस्कृताङ्ग्लभाषाकोशः अस्ति। तथा च आप्टे महोदयेन अपि प्रकाशितः एकः संस्कृताङ्ग्लभाषाकोशः विद्यते। एतेषु कोशेषु संस्कृतस्य सर्वे ग्रन्थाः न समाविष्टाः। इत्युक्ते वेदात् आरभ्य अद्यतनग्रन्थपर्यन्तं ये ग्रन्थाः सन्ति तेषां सर्वेषां समावेशः अत्र न। परम् अत्र कोशे वेदात् आरभ्य सर्वे ग्रन्थाः प्रतिशाखं ये सम्भूताः, प्रतिकालं ये उद्भूताः, तेषां सर्वेषां समावेशः अत्र कोशे विद्यते। 1,000 ग्रन्थेषु सङ्गृहीतः संस्कृतशब्दार्णवः सुरक्षितरूपेण अस्मिन् कोशागारे स्थापितः। पश्यामः अस्य संरचनाम्।
अयमस्माकं कोशागारः। अत्र 500,000-पुस्तकेभ्यः 15,00,000 शब्दाः एककोटिसङ्ख्यायुतेषु सन्दर्भपत्रेषु सङ्गृहीताः सन्ति। अस्मिन् प्रकोष्ठे शब्दसङ्ग्रहः अयम् अकारादिक्रमेण स्थापितः। तत्र प्रथमतः शब्दपत्रं वर्तते, तस्य पृष्ठे सन्दर्भपत्राणि विषयानुसारेण स्थापितानि। एतादृशस्य बृहत् प्रकल्पस्य कृते धनस्य महती आवश्यकता अस्ति। केन्द्रीयसंस्कृतविद्यापीठद्वारा केन्द्रसर्वकारेण तथा महाराष्ट्रराज्यसर्वकारेण अस्य कोशस्य मिलित्वा धनव्यवस्थितिः क्रियते। किन्तु एतादृशः महान् कोशः अनुदानेन विना प्रवर्तयितुं नैव शक्यते। अतः केन्द्रशासनस्य राज्यशासनस्य च पदानाम् आपूर्तिः अनुदानं च समयानुसारेण अपेक्ष्यते एव। एतावत्पर्यन्तम् एषः कोशः ग्रन्थरूपेण एव प्रकाशितः, किन्तु इदानीं केन्द्रीय DST प्रकल्पसाहाय्येन अचिरं कोशोऽयम् आन्लैन् माध्यमेन उपलभ्यते। अनेन अत्यन्तसुलभतया सर्वेषां कृते अस्य कोशस्य उपलब्धिः जगति सर्वत्र भवेत्। एतदर्थं विशेषतान्त्रिकसाहाय्यं CDEC पुणे इत्यनेन क्रियते। अद्वितीयः अयं कोशः संस्कृते विद्यमानज्ञानसम्पत्तिं प्रकाशयति। एतादृशकोशस्य कृते महान् प्रयत्नः अपेक्षते। यथा अत्र ज्ञानविज्ञानसंरक्षकाः शोधार्थिनः अहोरात्रं निजसर्जनशक्तिप्रदर्शनपुरस्सरं शब्दकोशसंवर्धनाय सङ्कल्पिताः सन्ति, तथा एव विदेशेभ्यः केचन विद्वांसः भारतम् आगत्य भारतीयज्ञानराशीनाम् अध्ययनार्थं प्रचारार्थं च सङ्कल्पिताः सन्ति। तेषु एव विद्वत्सु अन्यतमः भारतीयज्ञानपरम्परायाः प्रचारस्य अद्वितीयः सारथिः पद्मश्रीः फ्रान्समूलीयः प्रोफेसर् मिशेल् दनिनो वर्यः पूर्वमपि किं किं प्रतिपादितवान् इति पुनरपि शृणुमः, तदीयकार्यबलेन च उपकृताः भवामः। नमस्कारः। अद्य अस्ति वार्तावल्याम् एतादृशः विशिष्टातिथिः, यः हि फ्रांस देशे लब्धजन्मा, परञ्च भारतवर्षं प्रति विशेषरूपेण आकृष्टः। अतः एतेन विपुलभारतस्य भव्यतमस्य च ऐतिह्यस्य विषये अभिज्ञातुं स्वकीयं सम्पूर्णं जीवनं कृतम् अस्ति समर्पितम्। स्वागतं प्रोफेसर् मिशेल् दनिनो वर्य। नमस्कारः। प्रोफेसर मिशेल वर्य, भारतवर्षं प्रति कथं भवान् आकृष्टः अभवत् इति अस्मिन् सन्दर्भे अस्मान् बोधयतु सर्वप्रथमम्। As a teenager living in France, without any particular difficulty, my family was very harmonious and happy. I was doing well in my studies and so on. But I was feeling a deep dissatisfaction and almost an anxiety at the lack of direction that the Western development, intellectual developments, religious developments, cultural developments have been unable to give to human life. And I had those big questions which many people, of course, ask themselves: what is the use of all of this? Where does it go? Why are we, having those brilliant cities with people working from dawn to dusk and again the next day and again the next day, and basically not knowing what is the purpose of it all? This started a quest, and I kept reading as a teenager here and there, and I came upon collections of, let us say, sayings of Indian masters that including, for example, it included Sri Ramakrishna, Swami Vivekananda, Ramana Maharshi, and several more. And I felt immediately that there's something very central, very essential, at least to me and from my perception, and I wanted to go deeper. प्रोफेसर मिशेल वर्य, भवता ऋग्वेदे वर्णितायाः सरस्वती नद्याः विषये
प्रबल जिज्ञासावशात् गंभीरम अनुसंधानम अपि कृतम अस्ति। तत्संबद्धं भवता द लॉस्ट रिवर ऑन द ट्रेल ऑफ द सरस्वती इति पुस्तकम् अपि विलिखितम् अस्ति। भवतः अनुसारेण सरस्वती नद्याः अस्तित्व संदर्भे किम् अस्ति प्रबलं प्रमाणम्? So the pramana, the proof, is actually there in the texts. First of all, we have a long continuity in the text, successive texts of descriptions of that river in a very consistent manner, and a manner that depicts the decline of the river, gradual decline, ultimate extinction. So in the Rig Veda, it's a full river, Maho Arna Sarasvati, of mighty waters. And by the time of the Brahmanas, already the river has broken up somewhere, because there is a point called Vinashana, the loss of the river, the disappearance of the river, sometimes also called Adarshana in other texts. So something has happened to it. And the evolution continues. By the time of the Mahabharata, we find that the river gets lost in the sands of the desert. And though it reappears at other places, for example, Balarama conducts a pilgrimage from Prabhas, which may not be the same location exactly as today's Prabhas Patan. And upstream, all the way to the Shivalik hills. So there is a consistency of text. It is not at all a mythical river. We can speak of a mythical Saraswati only at Prayag, where, yes, artificially, as a kind of cultural device to remember the river, Saraswati was pinned on. There you may say it is mythical. But in Western India, from Shivaliks across Haryana, Rajasthan, Indian Punjab, and ultimately all the way to the Rann of Kutch, there is no need of proof, because the text is quite clear. And this is what led in the 19th century. We always think it's a recent discovery, not at all. What led a number of scholars, Sanskritists, geographers, Indologists, and beginning with a French geographer in 1855, Louis Vivien de Saint-Martin, who wrote a book on the geography of Northwest India based on the Rig Vedic hymns, where he identified this river clearly located by Rig Veda in the Nadistuti Sukta between Yamuna and Satluj. Satluj is Shatudri. And Shatadru rather. Shatadru will become Shatudri later. And clearly he identified, because of some recent topographic surveys by British military officials, this French geographer put together the textual evidence from Rig Veda, the recent topographic surveys, and what he called a recent tradition, or rather a continuous tradition, which still had a small Saraswati river already listed in British maps in the 18th century, clearly marked across a dozen maps in the 19th century. And he said all these three things together show us that this is the relic, this large bed identified in Haryana, Punjab, Rajasthan, called the Ghaggar River, and Hakra in what is today Pakistan, the continuation of the same wide and mostly dry bed, must have been the relic of the Vedic Saraswati River. So this was uttered in 1855, and immediately all Indologists, Sanskritists like Max Muller, archaeologists like Alexander Cunningham, and many others accepted this identification because it was quite obvious in a way, and therefore I consider that we do not need a proof. The river did exist. Why should a continuity of Indian texts across perhaps 2,000 years invent such a river and even its description of a declining and ultimately disappearing river? It would not make any sense. So this is very briefly the story of the river and its identification. And of course, I have gone into much
deeper details. And we have now a number of geological studies to also confirm that there was a very powerful river, but its evolution is a little more complex than what had been earlier thought. So that is another development. प्रोफेसर मिशेल वर्यो, अहं भवतः एतद् अपि मन्तव्यं ज्ञातुम् इच्छामि यत् संसाराय भारतीयस्य गणितशास्त्रस्य खगोलशास्त्रस्य च कियत् अवदानं भवान् पश्यति? Indian civilization interacted a lot with China, with Southeast Asia, all the way to Japan. It interacted with Central Asia. It interacted with Mesopotamia, with Greece, with Egypt in a more limited way, and with the Roman Empire later on, and so on. So this is essential if we, and of course with the Arabic civilization still later. So we forget that these interactions work in complex ways. So sometimes, yes, there is a transmission very clearly from India. For example, the decimal number based on the zero, and zero as a number, which is the great advance of India, because some other civilizations had a kind of a zero, but they could not make it a workable number. It was India that integrated zero as a full-fledged number in the system. This must have happened about first or second century of the Common Era, or AD if you prefer. So this was a very clear gift from India which has been traced. If we take the overall contribution, even in China in the 8th century, there was an established translation bureau where Indian scholars, and we have one named Gautama, staying there in China and contributing to the translation of Indian texts of mathematics and astronomy into Mandarin, the language at that stage of Chinese development. And therefore, I find objectively that India was much more a giver than a receiver as far as science and technology is concerned. Professor Michel Danino Varyo, भवतां साकं विहितः संवादः निश्चयेन भारत विषये अनुसन्धानरतानाम् अन्येषां वैदेशिकानां च कृते भविष्यति अतीव प्रेरणाप्रदः। अतः अहं भवते धन्यवादः करोमि। पुनः पुनः नमस्कारः। धन्यवादः। सम्यक्। इदानीं घटिका सूचिका शनैः शनैः विरामकालं सूचयति। किम् अन्ते अस्ति समीक्षकेभ्यः सूचना इति सत्वरं सूचयतु सत्यप्रिये। नूनम् इह सम्यक् स्मारितं भवता। दर्शकाः न विस्मरन्तु एतत् पाक्षिकीं गीतानुवादस्पर्धां। गीतानुवादाय गीतं तु पुनः स्मारयामः। तद्धि गीतमस्ति भूपेन हजारिका वर्य स्वर सुसज्जितम् एतत्। हे जय यशोदा नंदना हे मोहन जय यशोदा नंदन लीला जरा प्रभु मैं तो तेरी शरण हे यशोदा नंदन। एतस्य भक्तिरस परिप्लुतस्य गीतस्य अनुवादं कृत्वा आगामि सोमवासरम् अर्थात् नवेम्बर् मासस्य 21 दिनाङ्कं यावत् अवश्यम् एव सम्प्रेषयन्तु। ततः च आगामि शनिवासरे अर्थात् एतस्य मासस्य 26 दिनाङ्के गीतानुवादस्पर्धायाः परिणामः समुद्घोषयिष्यते। गीतानुवादैः सह अवश्यम् एव प्रेषयन्तु स्वीय प्रतिक्रियाः अपि। स्वमन्तव्यं प्रेषणाय प्रस्तूयमानम् अन्तर्जालीय सङ्केतादिकं निरीक्षन्तां भवन्तः। प्रियदर्शकाः, साम्प्रतम् अर्धहोरात्मकः वार्तावलीकालः अवसितप्रायः। प्रयातव्यमस्ति अस्माभिः। अनुज्ञापयन्तु अस्मान् आगामि सप्ताहे पुनरागमनाय। भवन्तः सर्वे सन्तुष्टन्तां सदा संस्कृतसागरे विलीनाः इति कामयमानाः समर्पयामः भवद्भ्यः नमो वाकान् वयम्। मयि मेधां मयि प्रजां मयि अग्निस्तेजो दधातु मयि मेधां मयि प्रजां मयि इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु।
दधातु मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो घ्राजो दधातु मयि मेधां मयि प्रजां मयि अग्निस्तेजो दधातु मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो घ्राजो दधातु जब आपने टोक्यो में ब्रॉन्ज मेडल जीता था तो सवाल के जवाब में आपने कहा था कि मुझे इसका रंग बदलना है। 2024 में जो पेरिस ओलंपिक उसमें पूरा करूँ और जो मेडल है उसका रंग चेंज करने की मैं पूरी कोशिश करूँगा। मिट्टी के जो खड़ा है उस पर आप दोबारा फोकस कर रहे हैं। मिट्टी से ही मैं यहाँ तक आया हूँ क्योंकि स्टार्टिंग में मैंने वहीं से की है, उसमें हमें पावर मिलती है। देश में खेलों का विकास भी जो है वो बहुत तेजी से हुआ है और पिछले 8 साल के दरमियान इसने एक नई बुलंदी हासिल की है। गवर्नमेंट का पूरा सपोर्ट मिल रहा है क्योंकि बहुत सारी स्कीमें बनाई हैं, टॉप स्कीम बनाई है, खेलो इंडिया स्टार्ट किया है। हमें ज़रूरत है ग्रास रूट से हमें अपने गेम को और मजबूत करने की। मेडल टैली में हम 1-2 नंबर पे आ सकते हैं। येन प्रेत्य सुखं वसे। अपि जानन्ति भवन्तः विश्वस्य महत्तमः कोशः कः इति? इदमेव ज्ञातुम् अद्य अहम् उपस्थिता अस्मि डेक्कन् कॉलेज मानित विश्वविद्यालये। Pramana, the proof, is actually there in the texts. First of all, we have a long continuity in the text, successive texts of descriptions of that river. वार्तावली कार्यक्रमस्य प्रसारणं प्रति शनिवासरे सायंकाले 6:00 अवश्यमेव अवलोकनीयम्। पुनः प्रसारणं च रविवासरे प्रातः 7:30 अवश्यमेव अवलोकयन्तु।